नमस्ते वासुदेवाय। अथ षड्विंशोऽध्यायः। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक्। यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः। ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं। यदाहुर्वर्णयेतत् हृदयग्रन्थिभेदनम्। अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः। प्रत्यग्धाम स्वयं ज्योतिर्विश्वं येन समन्वितम्। स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः। यद्रक्षैवोऽपि गता मभ्यपद्यते लीलया। गुणैर्विचित्राः सृजतीं स्वरूपाः प्रकृतिं प्रजाः। विलोक्य मुमुहे सद्यः स इह ज्ञाने गुहया। एवं पराभिध्यानेन कर्तृत्वं प्रकृतेः पुमान्। कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते। तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतं। भवत्य कर्तुरीशस्य साक्षिणो निर्वृतात्मनः। कार्ये कारणकर्तृत्वे कारिणं प्रकृतिं विदुः। भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम्। देवहूतिर्वाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तम। ब्रूहि कारणयोरस्य सदसच्च यदात्मकम्। श्रीभगवानुवाच यत्तत्र गुणमव्यक्तं नित्यं सदात्मकं। प्रधानं प्रकृतिं प्राहुरविशेषं विशेषवत्। पञ्चभिः पञ्चभिर्ब्रह्म चतुर्भिर्दशभिस्तथा। एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः। महाभूतानि पञ्चैव भूरापोऽग्निर्मरुन्नभः। तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे। इन्द्रियाणि दश श्रोत्रं त्वग्दृग्रसननासिकाः। वाक्करौ चरणौ मेढ्रं पायुर्दशमो उच्यते। मनो बुद्धिरहङ्कारश्चित्तमित्यन्तरात्मकं। चतुर्धा लक्ष्यते भेदो वृत्त्यालक्षणरूपया। एतावानेव सङ्ख्यातो ब्रह्मणः सगुणस्य सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः। प्रभावं पौरुषं प्राहुः कालमेके यतो भयम्। अहङ्कारो विमूढस्य कर्तुः प्रकृतिमीयुषः। प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवे। चेष्टा यतः स भगवान् काल इत्युपलक्षितः। अन्तः पुरुषरूपेण कालरूपेण यो बहिः समन्वित्येष सत्त्वानां भगवानात्ममायया। दैवाच्छुवितधर्मिण्यां स्वस्यां योनौ परः पुमान्। आदत्त वीर्यं सासुत् महत्तत्त्वं हिरण्मयम्। विश्वम् आत्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः। स्वतेजसा पिबत्तीव्रमात्मप्रस्वापनं तमः। यत्तत्सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं। यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकम्। स्वच्छत्वमविकारित्वं शान्तत्वमिति चेतसः। वृत्तिभिर्लक्षणं प्रोक्तं यथापां प्रकृतिः परा। महत्तत्त्वाद् विकुर्वाणात् भगवद्वीर्यसम्भवात्। क्रियाशक्तिरहङ्कारस्त्रिविधः समपद्यत। वैकारिकस्तैजसश्च तामसश्च यतो भवः। मनसश्चेन्द्रियाणां च भूतानां महतामपि। सहस्रशिरसं साक्षात् यमनन्तं प्रचक्षते। सङ्कर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयं। कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं। शान्तघोरविमूढत्वमिति वा स्यादहङ्कृते। वैकारिकाद् विकुर्वाणान् मनस्तत्त्वमजायत। यत् सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः। यद्विदुर्ह्यनिरुद्धाख्यं
ऋषिकाणामधीश्वरं शारदेन्दीवरश्यामं संराध्यं योगिभिः शनैः तैजसात्तु विकुर्वाणात् बुद्धितत्त्वमभूत्सति द्रव्यस्फुरणविज्ञानमिन्द्रियाणामनुग्रहः संशयोऽथ विपर्यासो निश्चयः स्मृतिरेव च स्वाप इत्यच्युते बुद्धेर्लक्षणं वृत्तितः पृथक् तैजसानिन्द्रियाण्येव क्रियाज्ञानविभागशः प्राणस्य हि क्रियाशक्तिर्बुद्धिर्विज्ञानशक्तिता तामसाच्च विकुर्वाणाद् भगवद्वीर्ये चोदितात् शब्दमात्रमभूत्तस्मान् नभः श्रोत्रं तु शब्दगम् अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नभसो लक्षणं कवयो विदुः भूतानां छिद्रदातृत्वं बहिरन्तरमेव च प्राणेन्द्रियात्मदृश्यत्वं नवसो वृत्तिलक्षणम् नवशः शब्द तन्मात्रा कालिगत्या विकुर्वतः स्पर्शो भवतत्तो वायुस्त्वक् स्पर्शस्य च संग्रहः मृदुत्वं कठिनत्वं च शैत्यमुष्णत्वमेव च एतत् स्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्वतः चालनं व्यूहनं प्राप्तिर्नेत्रत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणामात्मत्वं वायोः कर्माभिलक्षणं वायोश्च स्पर्श तन्मात्रा रूपं दैवेरिताद्भूत समुत्थितं ततस्तेजस् चक्षुरूपोपलम्भनं द्रव्याकृतित्वं गुणता व्यक्तिसंस्थात्वमेव च तेजस्त्वं तेजसः साध्वी रूपमात्रस्य वृत्तयः द्योतनं पचनं पान मदनं हिममर्दनं तेजसो वृत्तयस्त्वेताः शोषणं क्षुत्रडेव च रूपमात्राद्विकुर्वाणात् तेजसो दैव चोदितात् रसमात्रमभूत्तस्मात् दम्भो जिह्वारसग्रहः कषायो मधुरस्तिक्तः कट्वं ल इति नैकधा भौतिकानां विकारेण रस एको विविद्यते क्लेदनं पिण्डिनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदुभूयस्त्वमम्भसो वृत्तिस्त्वमाह रसमात्राद्विकुर्वाणा दम्भसो दैव चोदितात् गन्धमात्रमभूत्तस्मात् पृथ्वीघ्राणस्तु गन्धगः करम्भो पूतिसौरभ्य शान्तो ग्राम्लादिभिः पृथक् द्रव्यावयवो वैषम्यात् गन्ध एको विभिद्यते भाविनं ब्रह्मणः स्थानं धारिणं सद्विशेषणं सर्वे सत्त्वगुणोद्भेदः पृथ्वीवृत्तिलक्षणं नभो गुणविशेषोऽर्थो यस्य तच्छ्रोत्रमुच्यते वायोर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः तेजो गुणविशेषोऽर्थो यस्य तच्चक्षुरुच्यते अम्भो गुणविशेषोऽर्थो यस्य तद्रसनं विदुः भूमेर्गुणविशेषोऽर्थो यस्य साघ्राण उच्यते परस्य दृश्यते धर्मो ह्यः परस्मिन् समन्वयात् अतो विशेषो भावानां भूमावेवोपलक्ष्यते एतान्यसंहत्य यदा महदादीनि सप्त वै कालिकर्मगुणोपेतो जगदादिरूपाविशत् ततस्तेनानु विद्धेभ्यो युक्तिभ्योऽण्डम् अचेतनम् उत्थितं पुरुषो यस्मात् दुदतिष्ठ दशौ विराट् एतदण्डं विशेषाख्यं क्रमवृद्धैः दशोत्तरैः तोयादिभिः परिवृतं प्रधानेनावृतैर्बहिः यत्र लोकावितानोऽयं रूपं भगवतो हरेः हिरण्मया दण्डकोशात् उत्थाय सलिलेशयात् तमाविश्य महादेवो बहुधा निर्बिभेदकं निर्भिद्यतास्य प्रथमं मुखं वाणी ततो भवत् वाण्या वह्निरथो नासे प्राणोतो घ्राण एतयोः घ्राणाद् वायुरभिद्येताम् अक्षिणी चक्षुरेतयोः तस्मात् सूर्यो व्यभिद्येताम् कर्णौ श्रोत्रं ततो दिशः निर्विभेद विराजस्त्वग् रोमस्मस्वादयस्ततः तत् ओषधयश्चासन्
शिश्नं निर्विभिदे ततः रेतस्तस्मादाप आसन् निरभिद्यत वै गुदं गुदादपानोपानाच्च मृत्युर्लोके भयङ्करः हस्तौ च निर्भिद्येतां बलं ताभ्यां ततः स्वराट् पादौ च निरभिद्येतां गतिस्ताभ्यां ततो हरिः नाड्योस्य निरभिद्यन्त ताभ्यो लोहितमाभृतं नद्यस्ततः समभवन् नुदरं निरभिद्यत क्षुत्पिपासे ततः शातां समुद्रस्त्वेतयोरभूत् अथास्ति हृदयं भिन्नं हृदयान्मन उत्थितं मनसश्चन्द्रिमा जातो बुद्धिर्बुद्धिर्गिरां पतिः अहङ्कारस्ततो रुद्रश्चित्तं चैत्यस्ततो भवत् एते ह्यभ्युत्थिता देवा नैवास्योत्थापने शकन् पुनराविवशुखानि तमुत्थापयितुं क्रमात् वह्निर्वाचा मुखं भेजे नोदतिष्ठत्तदा विराट् घ्राणेन नासिके वायुर्नोदतिष्ठत्तदा विराट् अक्षिणी चक्षुषादित्यो नोदतिष्ठत्तदा विराट् श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत्तदा विराट् त्वचं रोमभिरोषध्यो नोदतिष्ठत्तदा विराट् रेतसा शिश्निमापस्तु नोदतिष्ठत्तदा विराट् गुदं मृत्युरपानेन नोदतिष्ठत्तदा विराट् हस्ताविन्द्रुवलेनैव नोदतिष्ठत्तदा विराट् विष्णुर्गत्यैव चरणौ नोदतिष्ठत्तदा विराट् नाडीर्नद्यो लोहितेन नोदतिष्ठत्तदा विराट् छत्रड्व्यामुदरं सिन्धुर्नोदतिष्ठत्तदा विराट् हृदयं मनसा चन्द्रो नोदतिष्ठत्तदा विराट् बुद्ध्या ब्रह्मापि हृदयं नोदतिष्ठत्तदा विराट् रुद्रोऽभिमतया हृदयं नोदतिष्ठत्तदा विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञः प्राविशद्यदा विराट् तदैव पुरुषः सलिलादुत्तिष्ठत् यथा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोधियः प्रभवन्ति विनायेन नोत्थापयितुमोजसा तमस्मिन् प्रत्यगात्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत्। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेये तत्त्वसमाम्नाये षड्विंशोऽध्यायः। श्रीकृष्णार्पणमस्तु।